द्वादशे चिन्तयेन्सु सदेवका सोत्तानං अधिगच्छन्ति अट्टकिंसञ्च मङ्गलम् देशितं देवदेवेन सब्बपापविनाशनं सब्बलोकहितक्ताय मङ्गलं तं वनामहे एवं मे सुतं एकं समयं भगवा सावत्यं विहरति जेतवने अनाथपिण्डिकस्य आरामे अतको अन्यतरा देवता अभिकन्ताय रत्या अभिकन्तवन्ना केवलकम्पितुमुपासित्वा येन भगवतेनुपसंगमित्वा विवादित्वा एकमन्तं अट्ठासि एकमन्तं चिताकोसा देवता भगवन्तं अर्थयज्जवासि बहुदेवा मनुष्यश्च मङ्गलानि चिन्तयन् आकन्तमानसन्तानम् असेवना च बालानां पण्डितानां च सेवना पूजा च पूजनीयानाम् एतं मङ्गलमुत्तमम् पतिरूपदेशवासो च उपेक्षागतपुण्यता अथ समापनिति च एतं मङ्गलमुत्तमम् बहुसचं च सिपं च विनयो च सुशिक्षितो सुभाषिता च या वाचा एतं मङ्गलमुत्तमम् मातापितुपठनं पुत्रदारसंगहो अनाकुला च कम्मन्ता एतं मङ्गलमुत्तमम् दानं च ब्रह्मचर्या च ज्ञातकानां च संगहो अनवद्यानि कर्माणि एतं मङ्गलमुत्तमम् विरति पापमज्जपाना च संयमो अपमादो च धम्मेषु एतं मङ्गलमुत्तमम् गारो च निवातो च सन्तुष्टे च तथान्यता कालेन धम्मश्रवणं एतं मङ्गलमुत्तमम् कान्ते च शोभचस्सता समनानं चक्षुषं कालेन धम्मसाकच्चा एतं मङ्गलमुत्तमम् तपो च ब्रह्मचर्यं च हरिसच्चानदर्शनं निब्बानसच्चिक्रिया च एतं मङ्गलमुत्तमम् उत्तस्य लोकधम्मे चित्तं यस्सङ्गकम्पति अशोकं विरचन्ते मम एतं मङ्गलमुत्तमम् एतादृशानि कृत्वान सम्पत्तमपराजिता सब्बत्र सुत्तिं गच्छन्ति तं तेषां मङ्गलमुत्तमम् एतेन सच्चवज्रेण सुत्थिते होतु सर्वदा एतेन सच्चवज्रेण सर्वदुःखा सर्वभया सर्वरोग सर्वान्तराया सर्वोपद्रवा विनश्यन्तु एतेन सच्चवज्रेण होतु ते जयमङ्गलम् स्मरणीयमेत्त सुत्तं यस्यानुभावतो यक्कामेव दर्शयति भीष्मं यं मे चिवानुयुञ्जन्तो रत्तिं दिवमतान्वितो सुखं सुपतिसुतो च पापं किञ्चिन पश्यति एवमादिगुणोपेतं परितं तं वनामहे करणीयमत्तकुशलेन यन्तं सन्तं पदम् अभिसमेच्छ सक्को जुश्च सुजुश्च स्वचो च समुद्रनतिमानि सन्तोषको च सुभरो च अपकिचो च सल्लामुपगुते शान्तिन्द्रियो च निवाको च अपगपोलेषु अननुविद्धो न च बुद्धं समाचरे किञ्चिन विनुपरिणोपवादिनो सुखिनो वा केनो हन्तु सर्वे सत्ता भवन्तु सुखिनः ये केचिपान भूतत्ते सावातावरावानवशेषा दिगावाय मन्तावामच्छमारसकानुकतुला दित्तिकावाय वादित्ताये चतुर्व वसन्त्य विदुरे भूतावा सम्पदे सत्ता भवन्तु सुखिनः नवरो परं निकुब्बेत नातिमन्येत कश्चिन्
व्यारोचना पटिसंज्ञानान्यमन्यसदुःखमिच्छया मातायतनियं पुत्रं आयुषायकपुत्रमराके एवंपि सर्वभूतेषु मनसंभावय परिमाणं मेत्तं च सर्वलोकस्मिन् मनसंभावय परिमाणं बुद्धं अदोच तिर्यं च संवादं अव्यरं सपत्रं तिक्तं चरं निसिन्नो वासयं वायातनस्सविलतमिद्दो एतं सतिं विविक्तया ब्रह्ममेकं व्यारचितमाहो दीप्तिं च अनुपगमशीलवादस्य मे सम्पन्नो कामेषु विनयेदं नयातु गम्भस्यं पुनरेतीति सच्चवज्जेन सत्तिते सर्वदा एतेन सच्चवज्जेन सर्वदुःखसर्वभय सर्वरोग सर्वान्तराय सर्वोपद्रवविनाशन्तु एतेन सच्चवज्जेन होतु ते जयमङ्गलन्ति।